एवं चतुर्दश जगन्मयतां गतस्य पातालम् ईशा तव पादतलं वदन्ति पादोर्ध्वदेशम् अपि देव रसातलं ते गुल्फद्वयं खलु महातलम् अद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्च ऊरुभागयुगलं वितलातले द्वे क्षोणीतलं जघनम् अम्बरमङ्गनाभिः वक्षश्च शक्रनिलयः तव चक्रपाणे ग्रीवामहः तव मुखं च जनः तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगताश्रितैरपि अन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदम् ईश्वर विश्वकन्द छन्दांसि केशव घनाः तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशः अश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् अधरोत्तरोष्ठौ तारागणाश्च रदनाः शमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः सिद्धादयः स्वरगणाः मुखरन्ध्रमग्निः देवाः भुजाः स्तनयुगं तव धर्मदेवः पृष्ठन्तु अधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजम् अम्बुजाक्षा कुक्षिः समुद्रनिवहाः वदनन्तु सन्ध्ये क्षेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्टसैन्धवमुखाः गमनन्तु कालः विप्रादिवर्णभवनं वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रम् अयि चक्रधरक्रियास्ते वीर्यं महासुरगणः अस्थिकुलानि शैलाः नाड्यः सरित्समुदयः तरवश्च रोमजीयात् इदं वपुः अनिर्वचनीयम् ईशा ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्य अन्तरात्मवपुषे विमलात्मने ते वातालयाधिपा नमोऽस्तु निरुन्धिरोगान्। ओं तत्सदिति श्रीमन्नारायणीये षष्ठं दशकं समाप्तं। श्रीहरये नमः। रमा रमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।